हरि ओम ओम जय जाग्रतो दूरमुदैति दैवन्तात् सुप्तशतथैवैति दूरंगमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु। येन कर्माणि पशो मनीघीणो यज्ञे कृणन्ति विदधे क्षुधीरा जलपूर्वं यशमन्तः प्रजानां तन्मे मनः शिवसंकल्पमस्तु। लेट मी रिमेम्बर द नेम ऑफ डॉक्टर कैटी पुल हु इज अ वेस्टर्न स्कॉलर स्पिरिचुअल टीचर। She stands among the 100 topmost spiritual teachers of the world. She has spent her life in studying Sanskrit literature, Sanskrit Shastra, especially Gita, Upanishads, Vedanta, and she takes class on these areas. And she has developed some lessons on Gita and Yoga, which are available in YouTube too. She states that the recitation of Sanskrit slokas or samhitas creates a type of vibration in our mind, and that vibration works as a health healing technology. I have also experienced same kind of feeling, same type of feeling in my life. After retirement, I have started to recite. I used to recite Srimad Bhagavad Gita and Srimad Bhagavatam from the very beginning, from my early childhood. But after retirement, I added one thing, that is music, and I made a practice of playing piano, harmonium. Then I made an attempt to learn some sankirtanam, some kirtans, and some alankaras of classical music, and some ragas like Raga Bhupali. And so some beautiful ragas like Raga Bhairavi, Raga Bhairava, Raga Yaman, Raga Bhupali, and all these things. And these have inspired me to create something new also. I have, I was inspired to create some of the stanzas in Malini meter. After playing piano, that inspired me. So music inspires to create something new, and learning of music does not depend on age factor. If we have interest, if we have keen interest, we can learn easily, because interest is the main thing. Now, while reciting Srimad Bhagavatam or Srimad Bhagavad Gita or Sanskrit Shastra, there may be some disturbances and from the nook and corner, because many people have become, most of the people at present have become more and more materialistic. They have no time to entertain, to recite these things. And let me remember a poet, romantic poet, American poet, Robert Frost, who was on his way home. It was a snowy evening. He has to pass through a forest, and then he was riding a horse. And all of a sudden, he came to see the beauty of nature. It was very attractive because it was snowy evening. The natural beauty was very attractive, so it attracted the mind of poet, and he stopped for a few minutes and watched the beauty of nature. He was very much influenced by the beauty of nature. And then he, all of a sudden, he remembered his responsibilities and duties to be performed before sleep, that means that death. And so he started to compose a poem, a beautiful poem with four lines, a stanza with four lines, which has been used by many scholars. The late Prime Minister of India, Pandit Jawaharlal Nehru, also liked it very much. And while delivering a speech at the very beginning or at the end, some of the scholars wanted to recite this beautiful stanza. The woods are lovely, dark and deep, but I have promises to keep, for miles to go before I sleep, for miles to go before I sleep. This is the stanza. And this explains that the life has become more and more materialistic. Although the beauty of nature is very attractive, but we have no time to stand and watch the beauty of nature, because we have to perform many duties and responsibilities before our death.
So that's why the world has become too materialistic. This way, let me recite now, let me recite 10th chapter of third canto of the Srimad Bhagavatam. अथ दशमोऽध्यायः विदुरोवाच अन्तर्हिते भगवति ब्रह्मालोकपितामह प्रजाः ससर्ज कतिधा दैहिकीर्मानसीर्विभो ये च मे भगवन् पृष्टास्त्वय्यर्था बहुवितम तान् वदस्वानुपूर्वेण छिन्देन सर्वसंशयान् अश्रुत उवाच एवं सञ्चोदितस्तेन क्षत्रा कौशारवो मुनिः प्रीतः प्रत्याह तान् प्रश्नान् हृदि स्थान्नथ भार्गव मैत्रेय उवाच विरिञ्चोऽपि तथा चक्रे दिव्यं वर्षशतं तपः आत्मन्यात्मानमावेश्य यदाह भगवान् यः तद्विलोक्याब्ज सम्भूतो वायुना यदधिष्ठितः पद्ममम्भश्चका तत्कालकृतवीरेण कम्पितं तपसा हेदमानेन विद्यया चात्मसंस्थया विवृध विज्ञानबलो न्यपाद् वायुं साहम्भसा तद्विलोक्य अभि यद्व्यापी पुष्करं यदधिष्ठितम् अनेन लोकान् प्राग् लीलान् कल्पितास्मीत्य चिन्तयत् पद्मकोशं तदाविश्य भगवत्कर्म चोदितः एकं व्यभाङ्क्षी दुरुधा त्रिधा भाव्यं द्विसप्तधा एतावान् जीवलोकस्य संस्थाभेदः समाहितः धर्मस्य ह्यनिमित्तस्य विपाकः परमेष्ठेशौ विद्रोवाच यदा त बहुरूपस्य हरेरद्भुतकर्मणः कालाख्यं लक्षणं ब्रह्मन् यथा वर्णनय प्रभो मैत्रेयोवाच गुणव्यतिकराकारो निर्विशेषो प्रतिष्ठितः पुरुषस्तदुपादानमात्मानं लीलया सृजत् विश्वं वै ब्रह्मतन्मात्रं संस्थितं विष्णुमाया ईश्वरेण परिच्छिन्नं कालेन व्यक्तमूर्तिना यथेदानीं तथाग्रे च पश्चादप्येतदीदृशं सर्वो नवविधस्तस्य प्राकृतो वैकृतस्तु यः कालद्रव्यगुणैरस्य त्रिविधः प्रतिसङ्क्रमः आद्यस्तु महतः सर्वो गुणवैषम्यमात्मनः द्वितीयस्तमोहतोऽहमो यत्र द्रव्यज्ञानक्रियोदयः भूतसर्गस्तृतीयस्तु तन्मात्रो द्रव्यशक्तिमान् चतुर्थ इन्द्रियः सर्गो यस्तु ज्ञानक्रियात्मकः वैकारिको देवसर्गः पञ्चमो यन्मयं मनः षष्ठस्तु तमसः सर्गो यस्तु बुद्धिकृतः प्रभो षडिमे प्राकृतः सर्गः वैकृतान्नपि मे शृणु हरजो भावो भगवतो लीलेयं हरिमे दशा सप्तमो मुखसर्गस्तु षड्विधस्तस्थुषां चयः वनस्पत्योषधिलता त्वक्षारा विरुधोर्द्रुमः उत्स्रोत सस्तमः प्रायः अन्तः स्पर्शा विशेषिणः तिरस्तामष्टमः सर्गः स्वोष्ठा विंशद्विधो मतः अविदो भूरितमसो घ्राणज्ञाह्य हृद्यवेदिनः गौरजो महिषः कृष्ण शूकरो गवयो रुरुः द्विषफः स्वपशवश्चे मे अविरुष्टश्च सतम खरोषो स्वतरो गौरः सरभश्चमरि तथा एते चैकसफः क्षेत्रः शृणु पञ्च नखान् पशुन् श्वाश्रिगा लो वृको व्याघ्रो मार्जारः सरसल्लघौ सिंहः कपिर्गजः कूर्मो गोधा च मकरादयः कङ्क गृध्रभट सेन भासभल्लुकबर्हिणः शंससारस चक्राहो काको लूकादयः खगः अर्वाक्स्रोतस्तु नवमः क्षतरेक विधो नृणां रजोऽधिकः कर्मपरा दुःखे च सुखमानिनः वैकृतास्तत्र वैकृताश्रय एवैते देवसर्ग सशतम वैकारिकस्तु यः प्रोक्तः कौमारस्तु भयात्मकः देवसर्गश्चाष्टविधो विबुधा पितरोऽसुरः गन्धर्वाप्सरसः सिद्धा यक्षरक्षांसि चारणः भूतप्रेतपिशाचाश्च विद्याध्रात् किन्नरादयः दशै ते विदुराख्याता सर्गास्ते विश्वसु कृता कृतः अतः परं प्रवक्ष्यामि वंशान् मन्मतराणि च एवं रजपुरतः स्रष्टा कल्पादिस्वात्मघोरहरिः सृजत्य मोघसङ्कल्प्य आत्मैवात्मानमात्मना इति श्रीमद्वात्मप्राणिपारंशं संहितां तृतीयस्कन्धितसमोऽध्याय श्रीहरये नमः अथ एकादशोऽध्यायः मैत्रेय उवाच चरमः सद्विशेषाणाम् अनेको संवित सदा परमाणु स विज्ञेयो नृणामैकभ्रमो यतः सत एव पदार्थस्य स्वरूपावस्थितः स्यात् यत् कैवल्यं परम महान् विशेषो निरन्तरः एवं कालोऽप्यनुमितः सौस्मे स्थौल्ये च सतम संस्थानभुक्त्या भगवान् अव्यक्तो व्यक्तभोग विभो सकाल परमाणुर्वै यो भुङ्क्ते परमाणुतां मतो सतो विशेषभोग्यस्तु सकालः परमो महान् अनुरुद्धौ परमाणु स्यात्र श्रेणु स्त्रया स्मृतः जालार्करस्य जालार्करश्म्यवगतः खमेवानुपतन्नगात् त्रसेरणो त्रसरेणो त्रिकं भुङ्क्ते यः काल त्रुटिः स्मृतः शतभागस्तु बोधस्यात्तैस्त्रिभिस्तु लवः स्मृतः निमेषस्त्रिलभो ज्ञेय आम्ना तस्ते त्रयः क्षणः क्षणान् पञ्चविधो काष्ठां लघुता दश पञ्च च लघु निवै समाम्ना तादश पञ्च च नाडिका ते द्वे मुहूर्तः प्रहर षड् षड्यामः सप्तवः नृणां द्वादशार्धपलोन्मानं चतुर्भिश्चतुरङ्गुलहे स्वर्णमासैः कृतच्छिद्रं यावत् प्रस्थ जलप्लुतं यामाश्चत्वारश्चत्वारो मर्त्यानामहनी उभे
कुम्भे पक्ष पंचदशा शुक्ल कृष्ण स मानद तयो समुचय मास पितृण तद हरनिशम दौता मृतु षडयनम दक्षिणम चोत्तरम दिवि अयने चाहनी प्राहुर्वत्सरो द्वादश स्मृत संवत्सर शतम नृणाम परमायुर निरूपित गरस तारा चग्रस्त परमाणु दिना जगद संवत्सर अवसान परेत्य निमिषो विभो संवत्सर परिवत्सर इडावत्सर एव च अनुवत्सरो वत्सर स विदुर एवं प्रभाष्यते यसृज शक्ति मुरुधो छ यसृज शक्ति मुरुधो छयन स्वशक्त्या पुंसो भ्रमाय दिविधावति भूत भेद कालाखेया गुणमयम कतिभ कर्तुभिर्वितन्वम तस्मै बलिम हरत पयन वत्सर पंचकाय विद्रोवाच पितृदेव मनुष्याणा मायुः परमिदं स्मृतं परेषां गतिमा चक्षु येषुः कल्पात् बहिर्विदः भगवान् वेदकालस्य गतिं भगवतो ननु विश्वं विचक्षते धीरा योगराधे न चक्षुषा मैत्रेय उवाच कृतं त्रेता द्वापर कलश्चेति चतुर्युगम दिव्यर्द्वादशभिर्वर्षैः सावधानं निरूपितं चत्वारि त्रीणि द्वे चैकं कृतादिषु यथाक्रमं संख्यातानि सहस्राणि द्विगुणानि शतानि च सन्ध्यां शयोरन्तरेण यकालः शतसङ्ख्ययो तमेवाहुर्युगं तज्ज्ञा यत् धर्मो विधीयते धर्मश्चतुष्पान् मनुजान् कृते स मनुवर्तते स एवान्देशधर्मेण व्येति पादेन वर्धता त्रिलोक्यायुगसहस्रं बहिरा ब्रह्मणो दिनं तावत्येव निशा तात यन्निमीलति विश्वश्रेय निशावसान आरब्धो लोककल्प अनुवर्तते यावद्दिनं भगवतो मनुं भुञ्जं चतुर्दश स्वं स्वं कालं मनुर्भुङ्क्ते साधिकां हेकसप्ततिं मनुन्तरेषु मनवस्तद्वंश्या श्रीशयः सुराः भवन्ति चैव युगपद सुरेशास्तानुये च तान् एष दैनन्दिनः सर्वब्राह्मस्त्रैलोक्यवर्तनः त्रियङ्गत्रिदेवानां सम्भवो यत्र कर्मभिः मनुन्तरेषु भगवान् बिभ्रत्सत्वं स्वमूर्तिभिः मन्वादिभिरिदं विश्वमवत्युदितपौरुषः तमो मात्रामुपादाय प्रति समृद्ध विक्रम कालेनागता शेष आस्ते तूषणी दिनाते तमेवान्वीये लोका भूरादयाश्रय निशायामृत्तायां निर्मुक्त शशिभास्कर त्रिलोक्यां दह्यमाना शक्त्या संकर्षणाग्निना यान्त्युष्मणा महरलोका जनम भृगुआ दयादिता ताव त्रिभुवनम सद्य कल्पान्तैधित सिंधव प्लावयन्त्युत्कटाक्टोपचण्डवाते ऋतोर्मय अत स तस्मिन् सलिल आस्ते नन्तासनो हरिः योग निद्रा निमीलाक्ष स्तूयमानो जनालय ही एवं विधैरहो रात्रि कालगत्योपलक्षित अपक्षितमिवास्यापि परमायुर्वयशतं यदर्धमायुषस्तस्य परार्धमभिधीयते पूर्वपरार्धोपक्रान्तो ह्यपरोद्य प्रवर्तते पूर्वस्यादपराधस्य ब्राह्मो नाम महानभोद् कल्पो यत्राभवद् ब्रह्म शब्दब्रह्मेति यं विदुः तस्यैव चान्ते कल्पोऽभूद् यं पद्मा यं पाद्ममभिचक्षते यद्धरेर्नाभिसरस आसील्लोकसरोरुहम् अयं तु कथितः कल्पो द्वितीयस्यापि भारत बाराह इति विख्यातो यत्रासीत् सुकरो हरिः कालोऽयं द्विपराधाख्यो निमेष उपचर्यते अव्याकृतस्तस्य अव्याकृतस्यानन्तस्य अनादिर्जगदात्मनः कालोऽयं परमाणुवादिर्द्विपराधान्त ईश्वरः नैवेशितुं प्रभुर्भुम्ना ईश्वरो धाममानिनां विकारैः सहितो युक्तैर्विशेषादिभिरावृतः आण्डकोशो बहिरयं पञ्चाशत्कोटिविस्तृतः दशोत्तराधिकैर्यत्र प्रविष्टः परमाणुवद् लक्षितेऽन्तर्गताश्चान्ये कोटिशो हिण्डराशयः तदाहुरक्षरं ब्रह्म सर्वकारणकारणं विष्णुर्धाम परं साक्षात् पुरुषस्य महात्मनः इति श्रीमद्त्माणिपालंशं संहितां तृतीयस्कन्धे एकादशोऽध्यायः श्रीहरये नमः भक्तिसुतौ तरुणौ गृहीता प्रेमैकरूपा सहसा विरासीत् श्रीकृष्णगोविन्द हरे मुरारे नाथे तिनामान्य मुहुर वदन्ति ॐ नमो नारायण विष्णवे नमः विष्णवे नमः विष्णवे नमः ॐ नमो नारायणाय श्री भगवानुवाच अक्षरं ब्रह्म परमं स्वभावोध्यात्मोच्यते भूतभावोद्भव करो विसर्ग श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ अष्टमोऽध्यायः अर्जुनोवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं गेयोऽसि नियतात्मभिः श्री भगवान वाच अक्षरम ब्रह्म परमं स्वभावोध्यात्मोच्यते भूतभावोद्भव करो विसर्ग कर्म संगीतः अधिभूतं क्षरो भाव पुरुषस्याधिदैवतम् अधियोहमि वात देहे देहे पीताम्बर अन्तकाले चमामेव स्मरण उक्त कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरण भावं त्यजतन्ते अत्यन्ते कलेवरं तं तमेव इति कौन्तेय सदा तद्भावावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मयर्पित मनोबुद्धिर्मामिवश्यस्य संशयम् अव्यासयोगितेन चेतसा न निगामिना परमं पुरुषं दिव्यं याति पार्थं चिन्तयन् कविं पुराणं मनुषासितारं मनोरणीयां समनुस्मर देह सर्वस्य दातारम् अचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात्
प्रयाण काले मनसाचले न भक्त्या युक्त योग बलेन चैव भ्रूर्मध्ये प्राणमावेश सम्यक् शतं परं पुरुष समुपैति दिव्यं यदक्षरं वेद विदो वदन्ति विशन्ति यद् योगितराघा यदि छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मुन्याध्यायात् मनः प्राणमाश्रितो योगधारणं उमितेकाक्षरं ब्रह्म विहारन्मा मनुस्मरणं यप्रयाति तेजं देहं सयाति परमां गतिम् अन्यचेता सतं व्योमास्मरति निर्देशा तस्यां सुलभा पार्थनीति युक्तस्य योगिनः माव्यत पुनर्जन्म दुःखालयम शास्त्रं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः आ ब्रह्म भुवनान् लोकः पुनरावर्तिनोर्जुन मा व्यति तुकौन्ते य पुनर्जन्म न विद्यते सहस्र युपर्यन्त मर्याद ब्रह्मणो विदुः रात्रिं यो सहस्रान्तं त्यो रात्र विदुः जनः अव्यक्ताद्व्यक्तयः सर्वा प्रवन्त्यरागमे रात्रिगमे प्रलीयन्ते तत्र व्यत सङ्गके भूतग्राम सेवायं भूतभूत प्रलीयते रात्रिगमे वशा पार्थ प्रवत्यरागमे प्रस्थ परस्तस्मात् भावो न व्यक्तो व्यक्तात् सनातनः यश सर्वेषु बुद्धेषु नश्येषु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहु परमां गतिं यं प्राप्य निवर्तन्ते तदाम परमं मम पुरुषस्य परपार्थ भक्त्या लभ्यस्तु न नया यशान्त स्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिमावृत्तिं च योगिना प्रयातायन्तं कालं वक्ष्यामि भरतर्षभ अग्नि ज्योतिरः शुक्ल षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनः धूमो राजेश तथा कृष्ण षण्मासा दक्षिणायनं तत्र चान्द्रमसम ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गति हेते जगत शास्त्रे मते एकया यत्नावृत्ति मन्यया वर्तते पुनः नैतेशेति पार्थ जानन् योगी मोहयति कश्चन तस्मात् सर्वेषु कालेषु योगी उक्तो भवाजुन वेदेषु यज्ञेषु तपसु चैव दानेषु यत्मन्य फलं प्रदेशम् अतिथि तत्सर्वमिदं विदित्वा योगी परं स्थानम् उपैति चाद्यम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णानं संवादे अक्षरब्रह्मयोग नाम अष्टमोऽध्यायः श्रीहरये नमः श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिहे पिब स्वामृतमेत देव गोविन्द दामोदर माधवेति गोविन्द गोविन्द हरे मुरारे गोविन्द गोविन्द मुकुन्द कृष्ण गोविन्द गोविन्द रथाङ्गपाणि गोविन्द दामोदर माधवेति ज्ञेयं गीता नाम सहस्रं ध्येयं श्रीपतिरूपमजस्रं ज्ञेयं सज्जन सङ्गे चित्तं ध्येयं दीनजनाय च वित्तं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते कस्त्वं कोऽहं कुत आयात कामे जननी को मे तात इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारं भज गोविन्दं गोविन्दं भज मूढमते यावद् वित्तोपार्जनशक्तस्तावन् निज परिभारो रक्तः पश्चात् धावति जर्जर देहे वार्तां पृच्छति कोऽपि न गेहे भज गोविन्दं गोविन्दं भज मूढमते यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायौ देहा पाये भार्या बिभ्यति तस्मिन् काये भज गोविन्दं गोविन्दं भज मूढमते कुरुते गङ्गासागर गमनं व्रतपरिपालनमथवा दानं ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्मशतेन भज गोविन्दं गोविन्दं भज मूढमते करारविन्दे न पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं शिरसा नमामि अहो बकीयं स्तनकालकूटं जिघांसया पायदप्य साध्वी लेभे गतिं धातृचितां तथोन्यं लेभे गतिं धातृचितां तथोन्यं कम्बादयालुं शरणं व्रजेम कम्बादयालुं शरणं व्रजेम हरेर्नाम हरेर्नाम नामैव मम जीवनं कलौ नास्त्येव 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 गतिरन्यथा हरेर्नाम हरेर्नाम नामैव मम जीवनं कलौ नास्त्येव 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 गतिरन्यथा नाम सङ्कीर्तनं यस्य सर्वपापप्रणाशनं प्रणामोद्दुःखशमनस्तं नमामि हरिं परं राधे कृष्ण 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 राधे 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 श्याम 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 राधे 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 कृष्ण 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 राधे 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 श्याम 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 राधे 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 कृष्ण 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 राधे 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 श्याम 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 राधे राधे हरे कृष्ण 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 हरे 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 राम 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे
Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Radha Krishna Bhagavan ki jai, Srimad Bhagavat Mahapuran ki jai, Vrindavan Bihari Lal ki jai, Rashtrapati Pashupatinath ki jai, Vaidik Sanatan Dharma ki jai, Bhakta Vatsala Bhagavan ki jai, Jai Jai Sri Radhe Shyam.